संस्कृत ई-पीजी पाठशालायां भवतीनां च हार्दिकं स्वागतम्। अहं डॉक्टर शिवशङ्करमिश्रः उत्तराखण्ड प्रान्तस्य कोटद्वारनगरस्य राजकीयस्नातकोत्तरमहाविद्यालयस्य संस्कृतविभागाध्यक्षः। अद्य तर्कसङ्ग्रह ग्रन्थम् अभिलक्ष्य न्यायवैशेषिकदर्शनस्य परिचयः इति विषयम् अवलम्ब्य अहम् अध्यापयिष्ये। सामान्यतः भारतीयं दर्शनं द्विविधं भवति, वैदिकं दर्शनम् अवैदिकं दर्शनं च। वैदिकं दर्शनं नाम आस्तिकदर्शनम्, अवैदिकं दर्शनं तावत् नास्तिकदर्शनमिति। वैदिकदर्शनेषु सांख्य योग न्याय वैशेषिक मीमांसा वेदांत दर्शनानि प्रसिद्धानि। अवैदिकदर्शनेषु चार्वाक जैन बौद्ध दर्शनानां परिगणनं क्रियते। ययोः दर्शनयोः तत्त्वमीमांसा दृष्ट्या ज्ञानमीमांसा दृष्ट्या च समानता भवति, तयोः दर्शनयोः संयुक्तरूपेण व्यवहारः क्रियते। यथा सांख्ययोगदर्शनं, मीमांसा वेदान्तदर्शनं, तथैव न्यायवैशेषिकदर्शनमपि। यतः न्यायदर्शने यानि तत्त्वानि स्वीकृतानि सन्ति तानि सर्वाणि तत्त्वानि प्रायः वैशेषिकैरपि स्वीकृतानि भवन्ति। तथा च वैशेषिकदर्शने यावन्ति तत्त्वानि स्वीकृतानि सन्ति प्रायः तानि सर्वाणि तत्त्वानि नैयायिकैः अपि स्वीकृतानि। अतएव न्यायवैशेषिकदर्शनम् इति रूपेण व्यवहारः भवति। न्यायदर्शने प्रमाणादिषोडशपदार्थानां तत्त्वज्ञानान्निःश्रेयसाधिगमः इत्यादिना प्रमाणादिषोडशपदार्थानां तत्त्वज्ञानेन मोक्षनिरूपणं कृतम्। एवमेव वैशेषिकदर्शने धर्मविशेषप्रसूतात् द्रव्यगुणकर्मसामान्यविशेषसमवायानां पदार्थानां साधर्मवैधर्म्याभ्यां तत्त्वज्ञानान् निःश्रेयसाधिगम इत्यादिना तत्त्वज्ञानस्यैव मोक्षलाभाय निरूपणं कृतम्। अत्र न्यायवैशेषिकदर्शनस्य विषये अस्माकं भारतीयदर्शनपरम्परायाम् एतयोः दर्शनयोः अत्यन्तं महत्त्वं प्रसिद्धं। यथा व्याकरणशास्त्रस्य अन्येषां समेषां शास्त्राणाम् उपकारकत्वं सिद्ध्यति, तथैव न्यायवैशेषिकदर्शनयोः अपि सर्वेषाम् अन्येषां शास्त्राणाम् उपकारकत्वं प्रसिद्धम्। अतएव उक्तं पाणिनीयं कणादं च सर्वशास्त्रोपकारकम्। न्यायवैशेषिकदर्शनस्य परिचयः। न्यायदर्शनस्य प्रवर्तको महर्षिगौतमः। अस्य दर्शनस्य अक्षपाददर्शनमिति अपरं नाम। आन्वीक्षिकी विद्या तर्कविद्या पदेनापि लोके व्यवहारः। अस्य दर्शनस्य मूलग्रन्थः न्यायसूत्रम्। न्यायसूत्राण्यवलम्ब्य एतस्य दर्शनस्य परिष्कारो विद्यते। दर्शनमिदं प्राचीनन्याय नव्यन्यायभेदेन द्विप्रकारकं प्रसिद्धम्। वैशेषिकदर्शनस्य प्रणेता महर्षिकणादः। दर्शनमिदम् औलूक्यदर्शनपदेनापि सुप्रसिद्धम्। अस्य मूलग्रन्थः वैशेषिकसूत्रम्। एतेष्वेव वैशेषिकसूत्रेषु विवेचितः सकलवैशेषिकसिद्धान्तः। भारतीयदर्शनपरम्परायां न्यायवैशेषिकौ अन्यतमं स्थानं भजेते। न्यायदर्शनं विशेषरूपेण प्रमाणशास्त्रम् इति कथ्यते। तर्कमाध्यमेन सत्यस्य असत्यस्य च निर्णयः एतस्य दर्शनस्य परमं लक्ष्यम्। तर्कशास्त्रं नाम न्यायशास्त्रम्। अत्र तर्कसङ्ग्रहप्रसङ्गे न्यायदर्शनमिति पदं न्यायवैशेषिकदर्शनयोः सङ्ग्राहकम्। यतः उभयोः दर्शनयोः प्रायशः समानतत्त्वप्रतिपादनात्। न्यायवैशेषिकदर्शने विद्यते सप्तपदार्थानां प्रपञ्चः, तस्य एव विस्तारः सकलन्यायवैशेषिकदर्शनप्रसङ्गः। न्यायदर्शने
षोडशपदार्थाः प्रतिपादिताः। वैशेषिकदर्शने च सप्तपदार्थाः प्रसिद्धाः सन्ति। सिद्धान्ततः षोडशपदार्थाः सप्तपदार्थान्तरभूताः। अतः उभयोः मते कुत्रचित् किमपि वैषम्यं विहाय प्रायशः सर्वत्र सिद्धान्तसाम्यं समाना च मतिः परिलक्ष्यते। अन्येषामपि आस्तिकदर्शनानाम् इव एतयोरपि दर्शनयोः परमं प्रयोजनं निःश्रेयसप्राप्तिरेव अस्ति। न्यायवैशेषिकदर्शनयोर्महत्त्वं प्रमेयसिद्धिः प्रमाणाद्धि इति शिष्टवचनेन प्रमाणेन प्रमेयपदार्थस्य सिद्धिर्भवति। प्रमायाः करणं प्रमाणं भवति। प्रमा च तद्वति तत्प्रकारकं ज्ञानं। प्रमायाः विषयाः प्रमेयाः वर्तन्ते। प्रमाणमपि प्रमाविषयत्वेन प्रमेयमेव। न्यायदर्शने प्रमाण, प्रमेय, संशय, प्रयोजन, दृष्टान्त, सिद्धान्त, अवयव, तर्क, निर्णय, वाद, जल्प, वितण्डा, हेत्वाभास, छल, जाति, निग्रहस्थानभेदेन षोडशप्रकारकाः पदार्थाः भवन्ति। वैशेषिकमते च द्रव्य, गुण, कर्म, सामान्य, विशेष, समवाय अभावाः सप्तपदार्थाः सन्ति। न्यायवैशेषिकयोः प्रमाणप्राधान्यदर्शनप्रसिद्धिः। आस्तिकवैदिकषड्दर्शनेषु उभयोरुभयोः दर्शनयोः विषयसाम्यम् अभिलक्ष्य द्वयोः संग्रहः प्रदर्शितः। यथा व्यक्ताव्यक्तज्ञ समानविषयत्वात् सांख्ययोगदर्शनं, वेदप्रतिपाद्यकर्म ब्रह्मविषयसमानत्वेन मीमांसा वेदान्तयोरैक्यम्। एवमेव विषयसाम्यत्वेन न्यायवैशेषिकयोः समानतन्त्रत्वं मनीषिभिः प्रदर्शितं। न्यायवैशेषिकशास्त्रं व्याकरणशास्त्रमिव सर्वशास्त्रोपकारकं। दर्शनेषु कणाददर्शनम् आदाय वेदाङ्गेषु च व्याकरणम् आदाय सर्वशास्त्रोपकारकत्वं सुप्रसिद्धं। पाणिनीयं कणादं च सर्वशास्त्रोपकारकं। सर्वागमेषु प्रवेशाय तर्कव्याकरणयोः सामान्यबोधाय तत्रापि च प्राथमिकप्रवेशाय तर्कसङ्ग्रहः, लघुसिद्धान्तकौमुदी इत्याख्ययोः प्राथमिकग्रन्थयोरुदयः इति विद्वत्ख्यातिः वरीवर्ति। दर्शनेषु न्यायवैशेषिकदर्शनस्य किमपि विद्यते स्वकीयं विशिष्टं महत्त्वं। स्वसिद्धान्तप्रतिपादनमात्रम् एव नास्ति प्रयोजनम् एतयोः दर्शनयोः, अपितु अन्यासां समासां विद्यानां प्रकाशकत्वम् अपि प्रसिद्धम्। अतएव न्यायभाष्यकारेण वात्स्यायनेन दर्शनमिदं प्रदीपीति संज्ञया विभूषितं। प्रदीपः सर्वविद्यानाम्, उपायः सर्वकर्मणाम्, आश्रयः सर्वधर्माणां विद्योद्देशे प्रकीर्तितः। तत्त्वबोधनाय तर्कस्य विद्यते महत्त्वम्। अतएव उच्यते वादे वादे जायते तत्त्वबोधः। अत्र वादशब्दः तर्कस्य पर्यायभूतः। तर्केण किं किं भवति, कस्तावल्लाभः तर्कस्य, किं किं कुरुते तर्कः इति विमर्शे स्मर्यते एष श्लोकः। मोहं रुणद्धि विमली कुरुते च बुद्धिं, सूते च संस्कृतपदं व्यवहारशक्तिं, शास्त्रान्तराभ्यसनयोग्यतया युनक्ति, तर्कश्रमो न कुरुते कमिहोपकारम् इत्यनेन पद्यवचनेन तर्कप्रमाणस्य महती प्रतिष्ठा वरीवर्ति। अतएव सर्वागमोपकाराय न्यायवैशेषिकोभयमतसिद्धान्तप्रतिपादकः तर्कसङ्ग्रहः प्राथमिकग्रन्थः अन्नम्भट्टेन विरचितः। काणादन्यायमतयोर्वालव्युत्पत्तिसिद्धये अन्नम्भट्टेन विदुषा रचितस्तर्कसङ्ग्रहः। शास्त्रीयविवेचनपद्धतिः न्यायदर्शनस्य अमूल्यो निधिः। प्रमाणस्य विशदां व्याख्यां विधाय यानि तत्त्वानि प्राकाश्यमानानि तैः समेषाम् अन्येषां दार्शनिकानाम् उपकारः कृतः। न्यायदर्शनस्य विलक्षणा तर्कसरणिः सर्वथा तत्त्वजनिका श्लाघनीया च विद्यते।
न्यायवैशेषिकदर्शनस्य प्रसिद्धाः आचार्याः प्रथमं महर्षिगौतमः। गौतमः न्यायदर्शनस्य प्रवर्तको मुनिः वर्तते। अस्योत्पत्तिस्थानं मिथिलाप्रान्तः। अक्षपादः अपरं नाम। असौ न्यायसूत्रस्य रचनाकारः। न्यायसूत्रादेव आरभ्यते न्यायदर्शनम् इति विदुषां विचारः। न्यायसूत्रस्य रचनाकालविषये विदुषां मतवैविध्यं विलोक्यते। न्यायसूत्रेऽस्मिन् 5 अध्यायाः सन्ति। प्रत्यध्यायाः आह्निकद्वये विभक्ताः। वात्स्यायनः। न्यायसूत्रस्य प्रथमभाष्यकारः वात्स्यायनः। पक्षिलस्वामी मल्लनाग इति नाम्नाप्यसौ प्रसिद्धः। ईशापूर्व 2य शताब्द्याम् एतस्य जन्म इति कथ्यते। न्यायसूत्राणाम् अत्यन्तं सारल्येन सुस्पष्टतया भाष्यम् अनेन विहितम्। न्यायसूत्रस्य क्लिष्टाः प्रसङ्गाः अनेन भाष्यमाध्यमेन अत्यन्तं सरलीकृताः। न्यायदर्शने एतस्य विद्यते महत्तमं योगदानम्। अनेन विरचितं भाष्यं वात्स्यायनभाष्यरूपेण सुप्रसिद्धम्। उद्योत्करः। न्यायवार्तिकस्य रचनाकारः आचार्य उद्योत्करः भरद्वाजगोत्रीयोऽयं ब्राह्मणः। पाशुपताचार्यः अपरं नाम प्रसिद्धमस्ति। न्यायवात्स्यायनभाष्ये वार्तिकं विलिख्य न्यायदर्शनस्य वैशिष्ट्यं प्रकाशितं। वार्तिककारस्य उद्योतकरस्य दर्शनेऽस्मिन् योगदानम् अविस्मरणीयमस्ति। वाचस्पतिमिश्रः। षड्दर्शनस्य सर्वमान्यः आचार्यो वाचस्पतिमिश्रः। मिथिलाप्रान्ते जन्म लब्धवान्। समस्तेषु भारतीयास्तिकदर्शनेषु भवान् सर्वतो प्रतिभासम्पन्न इति सुप्रसिद्धः। दर्शनपरम्परायां वाचस्पतिमिश्रो महान् दार्शनिकः। न्यायदर्शनक्षेत्रे वार्तिकटीकोपरि तात्पर्यटीकां विरच्य महान् उपकारः कृतो विद्यते। वैशेषिकदर्शनं विहाय सर्वेषु आस्तिकदर्शनेषु विविधाः टीकाः विरचिताः। तासु भामती, सांख्यतत्त्वकौमुदी, तत्त्ववैशारदी, न्यायकणिका प्रसिद्धाः टीकाः वर्तन्ते। तात्पर्यटीकायाः वैशिष्ट्यात् असौ तात्पर्याचार्यः इति नाम्ना सुविख्यातो अभवत्। जयन्तभट्टः। न्यायमञ्जरी इति ग्रन्थस्य रचनाकारः श्रीजयन्तभट्टः सुप्रसिद्धः नैयायिकः। न्यायदर्शनस्य अनेके सिद्धान्ताः ग्रन्थेऽस्मिन् सुस्पष्टतया निरूपिताः सन्ति। भासर्वज्ञः। न्यायसारग्रन्थस्य रचनाकारः भासर्वज्ञः। अस्य न्यायभूषणः इति अन्योऽपि सुप्रसिद्धो ग्रन्थः। उदयनाचार्यः। प्राचीनन्यायपरम्परायाम् उदयनाचार्यस्य विद्यते श्लाघ्यतमं स्थानम्। अनेन विरचितः ईश्वरसिद्धिसाधकः सुप्रथितः न्यायकुसुमाञ्जलिग्रन्थः। ग्रन्थेऽस्मिन् ईश्वरस्यास्तित्वविषये सयुक्तिकं मण्डनम् अनेन प्रकाशितम्। असौ उदयनाचार्यः, उदयनः, न्यायाचार्योदयनः, उदयाकरः, उदयङ्करः इत्यादि नाम्ना प्रसिद्धः विद्वत्समाजे। वस्तुतः न्यायवैशेषिकक्षेत्रे आचार्योदयनस्य सर्वाधिकं योगदानं सर्वाधिकग्रन्थरचनाश्चोपलभ्यन्ते। बौद्धमतविनाशाय अस्योदयः इत्यपि प्रसिद्धिः। नव्यन्यायपरम्परायाः संस्थापकः महान् नैयायिकः गङ्गेशोपाध्यायः। असौ नव्यन्यायपरम्परा प्रतिष्ठापकाचार्यो विद्यते। तत्त्वचिन्तामणिः अस्य मूलग्रन्थः। रघुनाथशिरोमणिः, मथुरानाथभट्टाचार्यः, जगदीशभट्टाचार्यः, गदाधरभट्टाचार्यः नव्यन्यायदर्शनस्य सुप्रसिद्धाः आचार्याः भवन्ति। महर्षिकणादः। वैशेषिकदर्शनस्य प्रवर्तको महर्षिकणादः। वैशेषिकसूत्रम् अस्य आधारग्रन्थः। औलूक्यदर्शनमपि एतस्य अपरं नाम। कणान् अत्तीति व्युत्पत्त्या कणादशब्दस्य सिद्धिः। कणभक्ष
कणभुक् इत्यपि नाम्ना विज्ञायते महर्षिः। वैशेषिकसूत्रे निगुम्फितं सर्वं वैशेषिकदर्शनसिद्धान्तं विशेषनामकपदार्थस्य स्वीकारादेव अस्य नाम वैशेषिकदर्शनम् इति। वैशेषिकदर्शनस्य परमाणुवादसिद्धान्तः अस्य दर्शनस्य वैशिष्ट्यं जनयति। प्रशस्तपादः। वैशेषिकसूत्रस्य प्रथमभाष्यकारः प्रशस्तपादः। व्योमशेखराचार्यः, श्रीधराचार्यः, उदयनाचार्यः, वल्लभाचार्यः, शङ्करमिश्रः, शिवादित्यमिश्रः, पद्मनाभमिश्रः, जगदीशभट्टाचार्यः, जगदीशतर्कालङ्कारप्रभृतयो विद्वांसः अस्य दर्शनस्य ग्रन्थकाराः, व्याख्यातारः, टीकाकाराश्च। अन्नंभट्टः आन्ध्रप्रदेशे चित्तूरुजनपदे जन्म लब्धवान् श्रीमदन्नंभट्टः। 17 शताब्द्याम् एतस्य जन्म इति श्रुतिः। न्यायवैशेषिकयोः एकत्र समावेशे अयम् अत्यन्तं दक्षः। उभयोः पदार्थयोः एकत्र विश्लेषणं बुद्धिचातुर्यं दर्शयति एतस्य। एतेन न्यायस्य 16 पदार्थाः वैशेषिकदर्शनस्य 7 पदार्थेषु अन्तर्भाविताः। गुणान्तर्गते बुद्धिविवेचनं कृतम्। अन्नंभट्टः सारल्येन पदार्थविवेचने अत्यन्तं दक्षः। लघुकाये तर्कसङ्ग्रहे विशिष्टातिविशिष्टा न्यायवैशेषिकसिद्धान्ताः सन्निवेशिताः। किमधिकं घटे उदधिः इति वचनं चरितार्थयति तर्कसङ्ग्रहः। एतस्य बहव्यः टीकाः विद्वद्भिर्विरचिताः। स्वयमेव अन्नंभट्टेनापि दीपिकानाम्नीं टीकां विलिख्य अस्य गौरवं पुनः पुनः प्रकाशितम्। श्रीशङ्करमिश्रः दर्भङ्गाप्रान्तान्तर्गतस्य सरसिवग्रामोत्पन्नः मैथिलोऽयं विप्रः। न्यायशास्त्रस्य सुप्रसिद्धोऽयं मनीषी। यथा न्यायशास्त्रे गतिः तथैव धर्मशास्त्रेऽपि साहित्यकलासु च। बाल्यकालादेव अत्यन्तं तीक्ष्णबुद्धिरासीत्। यदा अयं 5 वर्षीयः तदा एकस्यां राजसभायां स्वाभिमानेन स्वविषये एवम् उक्तम्। बालोऽहं जगदानन्द न मे बाला सरस्वती। अपूर्णे 5मे वर्षे वर्णयामि जगत्त्रयम्। तर्कसङ्ग्रहस्य परिचयः। न्यायवैशेषिकोभयदर्शनस्य प्रतिपादको अयं ग्रन्थः। अस्मिन् ग्रन्थे कणादमतानुसारं द्रव्यादिसप्तपदार्थानां निरूपणं विद्यते। द्रव्य, गुण, कर्म, सामान्य, विशेष, समवाय, अभावाः सप्तपदार्थाः इति। प्रमाणप्रकरणे न्यायदर्शने स्वीकृतानां चतुर्णां प्रमाणानाम् अत्र विवेचनं सम्प्राप्यते। प्रत्यक्षानुमानोपमानशब्दाः प्रमाणानि इति। एतेन न्यायदर्शनस्य अयं ग्रन्थः इत्यपि प्रतीयते। तर्कसङ्ग्रहः न्यायवैशेषिकदर्शनाभिमतपदार्थस्य संक्षिप्तसिद्धान्ततालिका ग्रन्थो विद्यते। ग्रन्थोऽयं न्यायवैशेषिकदर्शनस्य प्रवेशभूतो ग्रन्थः, द्वारभूतो ग्रन्थः। तर्क्यन्ते प्रमितिविषयीक्रियन्त इति तर्काः। द्रव्यादिपदार्थाः तेषां सङ्ग्रहः संक्षेपेण उद्देश्य लक्षण परीक्षा यस्मिन् स ग्रन्थः तर्कसङ्ग्रहः इति। सामान्यतः तर्कसङ्ग्रहे 5 प्रकरणानि प्राप्यन्ते। प्रत्यक्षपरिच्छेदः, अनुमानपरिच्छेदः, उपमानपरिच्छेदः, शब्दपरिच्छेदः, परिशिष्टप्रकरणं चैतानि। गागरे सागरम् इति सूक्तिः अत्र चरितार्थताम् एति। प्रायशः सर्वेपि न्यायवैशेषिकसिद्धान्ताः सूत्ररूपेण ग्रन्थेऽस्मिन् गुम्फिताः। विद्वत्समाजे अस्य ग्रन्थस्य विद्यते महती प्रतिष्ठा। अस्य प्रियास्पदत्वं मनीषिपरिषदि तु एतेनैव अनुभूयते यद्
अस्य भूयस्यः न्यायबोधिनी पदकृत्य प्रभृतयो व्याख्याः विलसन्ति। श्री गोवर्धन विरचिता न्यायबोधिनी टीका, श्री चंद्रज सिंह विरचितं पदकृत्यं, श्रीकृष्णवल्लभाचार्य विरचिता किरणावली, एताः टीकाः विद्यन्ते। स्वयमेव ग्रन्थकारेण अन्नंभट्टेन दीपिका व्याख्या विरचिता। संक्षेपतो अयं ग्रन्थः न्यायवैशेषिक सिद्धान्तस्य प्रथमतया सर्वश्रेष्ठ प्रकाशक इति। प्रत्यक्ष परिच्छेदः विषय विभाजन दृष्ट्या तर्कसंग्रहस्य प्रथमभागः प्रत्यक्ष परिच्छेदः। अस्मिन् परिच्छेदे द्रव्यादि सप्तपदार्थानां पृथिव्यादि नवद्रव्याणां रूपादारभ्य बुद्धिपर्यन्तानां चतुर्विंशतिगुणानां ततः यथार्थानुभवस्य करणस्य त्रिविधकारणस्य कार्यस्य प्रत्यक्षप्रमाणलक्षणस्य विवेचनं कृतम्। अर्थात् द्रव्य गुण कर्म सामान्य विशेष समवाय अभाव एतेषां सप्तपदार्थानाम् अत्र सर्वप्रथमं निरूपणं। ततः प्रथमपदार्थस्य द्रव्यस्य नवभेदाः पृथिवी जल तेज वायु आकाश काल दिक् आत्मा मन एतेषां नवद्रव्याणां निरूपणं विद्यते। तदनन्तरं चतुर्विंशतिगुणानां रूप रस गंध स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व ध्रुवत्व स्नेह शब्द बुद्धि सुख दुख इच्छा द्वेष प्रयत्न धर्माधर्म संस्काराणां चतुर्विंशति गुणानां निरूपणं कृतं। ततः यथार्थानुभवस्य प्रत्यक्षानुमानोपमान शब्दानां निरूपणम्, अनन्तरम् असाधारणकारणं करणम् इत्यादिना करणस्य निरूपणं, ततः कारणीयपूर्ववृत्तिः कारणम् इत्यादिना कारणस्य तस्य कारणस्य समवायि असमवायि निमित्तभेदानां निरूपणं, ततः कार्यस्य निरूपणं, तदनन्तरं प्रत्यक्षप्रमाणलक्षणं निरूपितमस्ति। अनन्तरं षड्विधप्रत्यक्षज्ञान हेतुरिन्द्रियार्थसन्निकर्षस्य विस्तरेण सोदाहरणं लक्षणं प्रतिपादितं। ततः अनुमानपरिच्छेदः। अनुमानपरिच्छेदान्तर्गतम् अनुमितिलक्षणं परामर्शलक्षणं व्याप्तिलक्षणं पक्षधर्मतालक्षणं पंचावयववाक्यानां लिंगत्रैविध्यं पक्षसपक्षविपक्षनिरूपणपुरस्सरं पंचविधहेत्वाभासानां विस्तरेण निरूपणं कृतम्। अर्थात् परामर्शजन्यं ज्ञानम् अनुमितिः इत्यादिना अनुमितिलक्षणं, व्याप्तिविशिष्टवैशिष्ट्यावगाहि ज्ञानं परामर्शः इत्यादिना परामर्शलक्षणं, यत्र यत्र हेतुः तत्र तत्र साध्यम् इति सहचर्यनियमो व्याप्तिः इत्यादिना व्याप्तिलक्षणं, ततः पक्षधर्मतालक्षणं, प्रतिज्ञा हेतु उदाहरण उपनय निगमन इत्ते पंचावयववाक्यानां निरूपणं, ततः केवलान्वयी अन्वयव्यतिरेकी केवलव्यतिरेकी इत्यादिना लिंगत्रैविध्यनिरूपणं, ततः संदिग्धसाध्यवान् पक्षः इत्यादिना पक्षनिरूपणं, ततः निश्चितसाध्यवान् सपक्षः इत्यादिना सपक्षनिरूपणं, अनन्तरं निश्चितसाध्याभावान् विपक्षः इत्यादिना विपक्षनिरूपणं कृतम्। अनन्तरं सव्यभिचार विरुद्ध सत्प्रतिपक्ष असिद्ध बाध इत्येवं पंचविधहेत्वाभासानां विस्तरेण निरूपणं कृतम् अनुमानपरिच्छेदे। तदनन्तरम् उपमानपरिच्छेदः। उपमानपरिच्छेदे उपमानस्य लक्षणं सादृश्यज्ञाननिरूपणम् उपमितेः स्वरूपं च प्रतिपादितम्। शब्दपरिच्छेदे शब्दलक्षणं वाक्यलक्षणं पदलक्षणं शक्तेः स्वरूपम् आकांक्षा योग्यता सन्निधिलक्षणपूर्वकं
द्विविधवाक्यानां स्वरूपं निर्धारितम्। अर्थात् शब्दपरिच्छेदे आप्तवाक्यं शब्दः इत्यादिना शब्दलक्षणं, पदसमूहो वाक्यम् इत्यादिना वाक्यलक्षणं। शक्तेः स्वरूपम् ईश्वरेच्छा या शक्तिः तस्याः शक्तेः स्वरूपम् आकाङ्क्षायाः योग्यतायाः सन्निधेश्च लक्षणं निरूपितम्। परिशिष्टप्रकरणे प्रामाण्यविचारः अयथार्थानुभवलक्षणम्, अवशिष्टगुणानां लक्षणं, कर्मलक्षणं, सामान्यलक्षणं, विशेषलक्षणं, समवायलक्षणं, चतुर्विध अभावानां प्रागभाव, प्रध्वंसाभाव, अत्यन्ताभाव, अन्योन्याभावानां विस्तरेण विवेचनं कृतम्। अनन्तरं प्रमाणादिषोडशपदार्थानां प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय वाद जल्प वितंडा हेत्वाभास छलजाति निग्रहस्थानानां सप्तपदार्थेषु द्रव्य गुण कर्म सामान्य विशेष समवाय अभाव इति प्रसिद्धेषु सप्तपदार्थेषु कथम अंतर्भावः तस्य विस्तरेण निरूपणं कृतमस्ति। अस्मिन् पत्रे न्याय वैशेषिक दर्शनस्य समानता प्रतिपादिता अस्ति। न्यायदर्शने येषां तत्त्वानां निरूपणं तेषामेव तत्त्वानां निरूपणं वैशेषिकदर्शनेऽपि विद्यते इति अत्र प्रतिपादितम्। अथ च न्यायवैशेषिकदर्शनस्य ये खलु प्रसिद्धाः सिद्धान्ताः पदार्थरूपेण द्रव्यगुणकर्म सामान्यविशेषसमवाय अभावाः तेषाम् अत्र निरूपणं सामान्यतया तेषामत्र संकेतः। न्यायदर्शनस्य किमस्ति वैशिष्ट्यं तस्य किं महत्त्वम् इत्यपि अत्र निरूपितम्। अथ च विशेषरूपेण न्यायवैशेषिकदर्शनस्य ये खलु प्रसिद्धाः आचार्याः तेषाम् आचार्याणां संक्षेपेण अत्र परिचयः। यथा न्यायदर्शनस्य प्रसिद्धाः आचार्याः महर्षिगौतमः, वात्स्यायनः, उद्योतकरः, उदयनाचार्याः, जयन्तभट्टप्रभृतयः न्यायदर्शनस्य विद्वांसः, तेषाम् अत्र संक्षेपेण परिचयः प्रदत्तः। अथ च वैशेषिकदर्शनस्य ये खलु प्रसिद्धाः आचार्याः वैशेषिकदर्शनस्य प्रवर्तकस्य महर्षिकणादस्य, अनन्तरं श्रीशङ्करमिश्रस्य, अन्नंभट्टस्य एतेषां दार्शनिकानाम् अत्र संक्षेपेण परिचयः प्रदत्तः। धन्यवादः।